अथ पंचामृतस्नानम् आप्यायस्व समेत ते विश्वतः सोमो वृष्णिं भवावाज्यस्य संगते श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः इति क्षीरेण स्नापयामि क्षीरस्नानान्तरं शुद्धोदकस्नानम् आपोहिष्टामयोभो स्नानं मध्ये तथा तनामहेरणाय चक्षुषे योऽवश्यवतमो रसस्तस्य भजयते यनः वसतिरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मधा भोजन यथा च अतिक्रावन्नो अकार्षं जिष्णोरस्वस्य वाजिनः स्वर्भिनो मुखाकल्पनायुगं शीतार्षदो श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः इति दध्नास्नपयामि दधिस्नानान्तरं शुद्धोदकस्नानम् आपोहिष्टामयो भवस्नानम् ऊर्जे तथातनामहेरणाय चक्षसे योऽवश्यवतमो रसस्तस्य भाजयते नः वसतिरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मथा आपोजन यथा च नः दधिस्नानान्तरं शुद्धोदकस्नानं समर्पयामि ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पन्नात्वच्छिद्रेण पवित्रेण वसो सूर्यसरस्वभिः श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः इति आज्येन स्नापयामि आज्यस्नानान्तरं शुद्धोदकस्नानम् आपोहिष्टामयोर्भो स्नानम् ऊर्जेत धातनामहेरणाय चक्षसे योऽवश्यवतमो रसस्तस्य भाजयते हनः वसतिरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मधा आपोजन यथा च नः आज्यस्नानान्तरं शुद्धोदकस्नानं समर्पयामि ओम मधुवातारतायते मधुक्षरन्ति सिन्धवः मार्वीर्नः सन्तोषधि मधुनक्तमतोषसि मधुमत्पाद्यवकुण्डजः मधुधौर्यस्य महत्पिता मधुमान्नो वनस्पतिर्मधुमागुमस्य सूर्यः माद्वी गार्वो भवन्तनः इति मधुना स्नपयामि श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः मधुना स्नपयामि मधुस्नानं शुद्धोदकस्नानं आपोहिष्टामयो भो स्नानम् ऊर्जे तथातना महेरणाय चक्षसे योऽवश्यवतमो रसस्तस्य भाजयते हनः वसतिरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मथा आपोजन यथा च नः अथस्नानान्तरं शुद्धोदकस्नानं समर्पयामि स्वादुः पवसि दिव्याय जन्मने स्वाधिरिन्द्राय स्वहवीतु नाम्ने स्वाधिर्मित्राय वरुणाय वायवे बृहस्पति मधुमामथाभ्या श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः इति सर्करेण स्नापयामि सर्कस्नानान्तरं शुद्धोदकस्नानम् आपोहिष्टामयो भवस्नानम् ऊर्जे तथा तनामहेरणाय चक्षसे योऽवश्यवतमो रसस्तस्य भाजयते हनः वसतिरिव मातरः तस्मा अरण्यमामवो यस्य क्षयाय जन्मथा आपोजन यथा च नः यः फलनिर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चद्गोहसः इति फलोदकेन स्नापयामि अन्नपतेर्नस्य नो देह्यनमेवस्य सुष्मिणः प्रप्रदातारं तार्षपूर्जं नो देहि द्विपदे चतुष्पदे श्री सांग सपरिवार समेत विष्णु गणेश आदित्याम्बिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोमदेवताभ्यो नमः इति अन्नाभिषेकं समर्पयामि रुद्राय ओम नमस्ते रुद्रमण्यवतो तैषवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुत ते नमः यात ईशु शिवतमा शिवं भभूवते धनुः शिवा शरव्याया तवतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरुमाहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाश्चावतामसि यथा नः सर्वमिज्जगत् यक्ष्मगुंसुमन असतु अध्यवोचदति वक्ता प्रथमो दैव्योऽभिषग् अहीगुश्च सर्वाञ्जम्भयः सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणोदबभ्रुषमङ्गलः ये चेमागुं रुद्र अभितो दिक्षु श्रिताः सहस्रसो वैशागुं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशं नदृशन्नुदार्यः उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्मनस्त्वयोरात्नीयोर्जां याश्च ते हस्त इषवपराता भगवो वपा अवतत्यदनुस्त्वगुं सहस्राक्षसतेषु ते निशीर्य शल्यानामुखा शिवो नः सुमना भव
विज्यं धनुक्कपर्दिनो विसल्यो बाणवागुम् उत अने सन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैषदिस्तवारे अस्मिन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः स्तीर्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः मे मयश्च मे प्रियं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रवणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मृतं च मे यक्ष्में च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शैनं च मे सूषा च मे सुदिनं च मे श्री सांग सपरिवार समेत विष्णु गणेश आदित्यांबिका सहित विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। अन्नाभिषेकानन्तरे यथाशक्ति कर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। हर नमः पार्वती पतये हर हर महादेव हर शंभो शंकर शंकर। सर्वाणि रूपाणि शुक्लधीरः नामानि कृत्वा दिवदन्नदास्ते दूर्वादलैः बिल्वपत्रैः पुष्पर्वाचननक्षत्रैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। ॐ नमो गणपतये स्कन्दपूर्वजाय नमः। ॐ भूर्भुवस्सुवः ॐ ह्रूं ह्रैं उदगादयमादित्यविश्वेन सहस्रः ॐ ह्रैं ॐ आदित्यविश्वेभ्यो नमः। यस्तुतिः प्रियतो भद्राजभूयादाय मनों श्रियः पञ्चविंशत्यन्ति श्रीकानसमुद्रपेत् आनन्दः कर्तमे सेवचिकीर्षिताः वशयस्ते त्रयः चित्राः सुयन्ति देवी देवता घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। श्री सांग सपरिवार मनस्व संकल्पों वैदिक श्री विद्यापीठ मंडप सहिताबाई सर्वाभ्यो देवताभ्यो सहित श्री महामाया शिवाचंडिका पंचायत देवता सहित कार्तिक मासोत्सवांगत्वेन आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। कर्पूर आनंद नीराजनं दर्शयामि। आनंद नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्करोमि नमः पार्वती पतये हर हर महादेव हर शंभो शंकर श्रीमद्रमारमण गोविंद।